మీరు పూజ చెయ్యనక్కర్లేదు, దీపం వెలిగించక్కర్లేదు, స్నానం చేయకపోయినా పర్వాలేదు. ఈ సుబ్రహ్మణ్య స్వామి వారి మంత్రం ఒక్కసారి వింటే చాలు మీ తలరాతలే మారిపోతాయి. ఓం శటాననం కుంకుమరక్తవర్ణం మహామతిం దివ్యమయూరవాహనం రుద్రస్య సూనుం సురసైన్యనాథం గుహం సదాహం శరణం ప్రపద్యే కనకకుండలమండితషణ్ముఖం కనకరాజివిరాజితలోచనం నిశితశస్త్రశరాసనధారిణం శరవణోద్భవమీశసుతం భజే सिन्दूरारुणमिन्दुकान्तिवदनं केयूरहारादिभिः दिव्यैराभरणैर्विभूषितधनुं स्वर्गस्य सौख्यप्रदम् अम्भोजाभयशक्तिकुङ्कुटधरं रक्ताङ्गरागांशुकं सुब्रह्मण्यमुपास्महे प्रणमतां सर्वार्थसंसिद्धितं वन्दे शक्तिधरं शिवात्मतनयं वन्दे पुलिन्दापतिं वन्दे भानुसहस्रमद्भुतनिभं वन्दे मयूरासनं वन्दे कुक्कुटकेतनं सुरवरं वन्दे कृपाम्भोनिधिं वन्दे कल्पकपुष्पशैलनिलयं वन्दे गुहं षण्मुखं द्विषट्भुजं षण्मुखमम्बिकासुतं कुमारमादित्यसमानतेजसं वन्दे मयूरासनमग्निसम्भवं सेनान्यमध्याहमभीष्टसिद्धये ध्यायेच्छन्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितं पालार्गद्युतिषत्किरीटविलसत् केयूरहारान्वितं कर्णालङ्कृतकुण्डलप्रविलसत् कण्ठस्थलैः शोभितं काञ्चीकङ्कणकिङ्किणीरवयुधं शृङ्गारसारोदयं ध्यायेद्दीप्सितसिद्धितं शिवसुतं श्रीत्वादशाक्षं गुहं पाणङ्केटकमङ्गुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिन्द्रिशूलमभयं तोर्पितृतं षण्मुखं भास्वच्चन्द्रमयूरवाहशुभकं चित्राम्बरालङ्कृतं काङ्केयं वह्निगर्भं शरवणजनितं ज्ञानशक्तिं कुमारं सुब्रह्मण्यं सुरेशं गुहमचलदितं रुद्रतेजस्वरूपं सेनान्यं तारकघ्नं गजमुखसहजं कार्तिकेयं शठास्यं सुब्रह्मण्यं मयूरध्वजरथसहितं देवदेवं नमामि षण्मुखं द्वादशभुजं द्वादशाक्षं शिखिध्वजं शक्तिद्वयसमायुक्तं वामदक्षिणपार्श्वयोः शक्तिं शूलं तथा खड्गं केटं चापं शरं तथा कण्ठांश्च कुङ्कुटं चैव पाशं चैव दताङ्कुशम् अभयं वरदं चैव धारयन्तं गराम्बुजैः महापालं महावीर्यं शिखिवाहं शिखिप्रभं किरीटकुण्डलोभेतं कण्ठितोद्दण्डधारकं मण्डलीकृतकोदण्डं काण्डैक्रौञ्चधराधरं धारयन्तं दुरादर्शं दैत्यदानवराक्षसैः देवसेनापतिं देव कार्यैकनिरतप्रभुं महादेवतनूजातं मदनायुतसुन्दरं चिन्तये हृदयाम्भोजे कुमारमपि तेजसम्।